శ్రీమాత్రే నమ మోకపంచశతి నాలుగవ శతకం శతకములోని తొంభై ఒకటవ శ్లోకం నుండి లాస్ట్ శ్లోకం వరకు జాగర్తి దేవి కరుణాశుక సుందరీతే తాటంకరత్న ఋచిదాడి కామాక్షి నిర్భర పుంజ माहेन्द्रनीलमणिपञ्जरमध्यभागे कामाक्षि सत्कुबलयस्य सगोत्रभावात् आक्रामतिश्रुतिमसौ तव दृष्टिपातः किञ्च स्फुटं कुटिलतां प्रकटीकरोति भ्रुवल्लरी परिचितस्य फलं किमेतत् एषा तवाक्षि सुषमा विषमा नारा च वर्षलहरीनगराजकन्ये शङ्के करोति श हृदि धैर्यमुद्रा श्रीकामकोटियदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन य शिवे मम शोकसिन्धुम् मारद्रुहामकुटसीमनिलाल्यमाने मन्दाकिनीपयसि ते कुटिलं चरिष्णुः सन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षिसंवलितमौक्तिककुण्डलांशु का चञ्चत्स्मितश्रवणचामरचातुरीकः स्तम्भे निरन्तरमपाङ्गमये भवत्या बद्धश्च कास्तिमकरध्वजमत्तःस्ति यावत्कटाक्षरजनी समयागमस्ते कामाक्षितावदचिरान्नमतां नराणाम् आविर्भवत्यमृतदीधितिबिम्बमम्ब संविन्मयं हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षिकल्पविटपीव भवत्कटाक्षो दित्सु समस्तविभवम् नमताम् नराणां। भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम् अज्ञातभक्तिरसमप्रसरद्विवेकम् अत्यन्तगर्वमनधीतसमस्तशास्त्रम् अप्राप्तसत्यमसमीपगतं च मुक्तेः कामाक्षि नैव तव काङ्क्षति दृष्टिपातः अत्यन्तशीतलमनर्गलकर्मपाका काकोलहारिसुलभं सुमनोऽभिरेत पीयूषमेव तव वीक्षणमम्ब किन्तु भेदः पातेन लोचनरुचेस्तव कामकोटी पोतेन पातकपयोधिभयातुराणाम् पूतेन तेन नवकाञ्चनकुण्डलांशु वीतेन शीतलयभूधरकन्यके माम् एतत्कटाक्षशतकम् घनसारम्यम् भक्त्या सकृत्पठति यकृतनित्यकर्मा तस्मै प्रसीदतितरां किल कामकोटी धर्मार्थकामम परमं च सौख्यम् इति श्रीकटाक्षशतकं सम्पूर्णं जै कञ्चिकामाक्षि मातकू जै जै एकाम्बरनाथस्वामिकी जै नमः पार्वतीपतये हर हर महादेव